प्रार्थनया वयं वर्गस्य प्रारम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती शेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदाम् जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। येनाक्षरसमाम्नाय मदिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः आगतेभ्यः मम नमस्कारान् व्याहरामि। अद्य कदाचित् एकविंशतितमः वर्गः, कदाचित् द्वाविंशतिः वर्गः, न जाने। एकविंशतितमः वर्गः उत्तमम्। यत् एतावत्पर्यन्तम् अधीतं पाणिनिना धातुपाठे द्विसहस्र धातवः उक्ताः। ये धातवः दशसु गणेषु विभक्ताः सन्ति। गणानां नामानि मनसि सन्ति वा? वाणिश्री भगिनी अन्म्यूट् भवतु। श्लोकेन श्लोकेन माध्यमेन न वा? जानामि, न जानामि एवं वदतु। वक्तुम्। एवमेव श्लोकं न परन्तु वक्तव्यं। दृष्ट्वा वदतु वक्तुं। नो इदानीं दृष्ट्वा आवश्यकता नास्ति। इदानीं वादित्रय द्रष्टुं वक्तुं दृष्ट्वा वक्तुं शक्नोमि। दृष्ट्वा न। मैथिली भगिनी प्रयत्नं करोतु। Bhavadi, Adadi, then something is there, then Swadi, in between I have left one Mahodaya, sorry. Juhotyadi, Swadi, Divadi, and then Swadi, Divadi, Swadi, Tudadi, and then Rudadi is there. Tudadi, Rudadi, Churadi, Churadi. Tanadi, Churadi. Triadi, Chunadi. I have in between left some Mahodaya, sorry. So you have to speak in the same format as the Panini has written. Vadadyadi juhotyadirvadi swadirevacha tadadishcha rudhadishcha tanukryadi churadayah. A small request, Mahodaya, just this audio clip alone you send it, we'll be listening to it like shloka every day. Vadadyadi juhotyadi divadi swadirevacha tudadishcha rudhadishcha tanukryadi churadayah. इते गणाः सन्ति। प्रत्येकस्य गणस्य गणचिह्नरूपेण विकरणप्रत्ययाः भवन्ति। एते विकरणप्रत्ययाः सार्वधातुकलकारेषु आगच्छन्ति। किं नाम सार्वधातुकं? सुब्बाराव महोदय वदति वा? सार्वधातुकम् इत्युक्ते किम्?
महोदय क्या What? सार्वधातुकम् इत्युक्ते सार्वधातुकप्रत्ययः किं नाम लट् लोट् सार्वधातुकम् लङ् विद्रिङ् किं नाम सार्वधातुकम् इत्युक्ते तस्य संज्ञा तस्य तिंशित् व्याख्या सार्वधातुकम् हा तिंशित् सार्वधातुकम् इति किं Hmm. बुध्यते अनेन what do we understand if I say a sutram called Tingshit Sarvadhatukam? What does it say, the sutra? तिङ् अष्टादश तिङ् प्रत्ययाः एकविंशति सुप्रत्ययाः इति सार्वधातुकम् पुनः एकवारं भवता किम् उक्तं तिंशित् सार्वधातुकं तिंसुप् सार्वधातुकं न उक्तं खलु तिंशित् तिंशित् सार्वधातुकं सार्वधातुकम् तर्हि षट् इत्युक्ते किम् तिङ् प्रत्ययाः षित् प्रत्ययाः षट् मिलित्वा इत्युक्ते किम् षित् इत्युक्ते शान्तिनं शत्रु शानचि नामानि आवश्यकता नास्ति यस्मिन् प्रत्यये तालव्यषकारस्य इति संज्ञा भवति सः प्रत्ययः षित् प्रत्ययः षित् प्रत्ययः करेक्ट् आम् तालव्यषकारस्य इति संज्ञा भवति सः तालव्यषकारः षित् प्रत्ययः आम् तर्हि पुनः एकवारं वदतु तिंशित् सार्वधातुकं किं बोधयति इदं सूत्रम् तिंशित् शारदातुकं तिङ् अष्टादश प्रत्ययाः षित् प्रत्यये कः षित् भूत्वा वः षित् इति श इत्यस्य सः षित् प्रत्ययः शकार शायत् यस्य सः शानच् शत्रु शानच् इति दशः प्रत्ययः अस्ति तर्हि एकं प्रश्नं प्रष्टुं शक्नोमि वा? इदानीमेव मया वर्गस्य आरम्भं कृतं प्रश्नः आगच्छति वा मनसि वदतु वदतु तिङ् इत्युक्ते लकाराणां प्रत्ययाः सन्ति तथा च षित् इत्युक्ते गणप्रकरणातः धातुगणतः षित् प्रत्ययाः सकारस्य इत् तालव्य अस्तु वा? अस्तु षित् प्रत्ययस्य यस्मिन् प्रत्यये तालव्यषकारस्य इत् संज्ञा भवति सः प्रत्ययः षित् भवति एतेषु विकरणप्रत्ययाः अपि अन्तर्भवन्ति तथा कृत् प्रत्ययः अपि अन्तर्भवति so it includes both vikran pratyaya as well as krut pratyaya da shap shan sha these are all vikran pratyaya shatru shanach chanash not chanash sha iti pratyayah te sarve krut pratyayah astu कुत्र विकरण प्रत्ययस्य प्रयोगं कुर्मः कुत्र न कुर्मः भारती भगिनी विकरण प्रत्ययः लकारे यत्र तिंशित् शेष आर्धधातुकाः तस्मिन् एतद् लकाराणां केवलं लकाराणां प्रत्यय अष्टादश सन्ति ते युज्यते तथा ते स्वयं कृतप्रत्ययाः सन्ति ते युज्यते तस्मिन् मम प्रश्नः अयम् आसीत् कुत्र विकरणप्रत्ययाः युज्यन्ते गणविकरणप्रत्ययाः गणविकरणं गणानां विकरणप्रत्ययाः ये सन्ति लोट् कुत्र युज्यन्ते लट् लोट् लङ् तथा विधि च एते लकाराः कीदृशाः लकाराः सार्वधातुकाः लकाराः सन्ति सार्वधातुकः लकाराः इदानीं किं नाम सार्वधातुकलकाराः वदतु भवानी भगिनी वदति वा किं नाम सार्वधातुकलकाराः I am not asking for the names of the lakaras. It has already been given by Bharti Bhagini. Why they are called Sarvadhatuka and why they are called Ardhatuka?
सार्वधातुक लकार यदि मया अवगमनं अवगम्यते अत्र पित् अस्ति आर्धधातुक लकारे पित् नास्ति इति अहं मन्ये तदेव तस्य नाम सार्वधातुकनाम इति उच्यते इति अहं मन्ये साधु वा इति भवान् एव वक्तव्यं न न मया तो वक्तव्यमेव यदा कोऽपि अन्य उत्तरं न ददाति तर्हि मया तो वक्तव्यमेव भवति खलु परन्तु अहं अहं भवतः ज्ञातुम् इच्छामि सार्वधातुकलकारः इत्युक्ते कः लकारः अथवा कः लकारः किं वयं वदामः यत् ये अयं सार्वधातुकलकारः what is the identification of the sarvadhatuk lakara we have now identified sarvadhatuka and ardhadhatuka pratyaya now lakara how to identify a sarvadhatuk lakara and ardhadhatuk lakara we have seen that क्षम्यतां महोदय क्षम्यतां विकरणस्य तत्र द्विधा भिद्यते शुभलक्ष्मी महोदय वदतु महोदय अहं चिन्तयामि टित् लकाराः सर्वे सार्वधातुकलकाराः इति न तर्हि विधिलिङ्गलकारः तु आगच्छति खलु विधिलिङ्गलकारः तु गित् लकार आमामाम् नास्ति उषा शर्मा महोदय किमपि वक्तुम् इच्छति वा तर्हि अनम्यूट भवतु लट लंग लोट मैंने नाम नहीं पूछा मैंने सिर्फ पूछा सार्वधातुक लकार को आप कैसे पहचानेंगे या मैंने बोला सार्वधातुक आप बिना सोचे सार्वधातुक बोल देगी क्या क्योंकि मैंने बोला है क्यों मैंने आप सोचे भवन्तः यदा मनसि आनयति चेत् मया पूर्वम् उक्तम् आसीत् विकरणः द्विधा भिद्यन्ते गणविकरणप्रत्ययः तथा लकारविकरणप्रत्ययः तर्हि यदा यदा प्रत्ययः वयं स्थापयामः भूधातुना सह वयं लट् लकारस्य वर्तमाने लट् इत्यनेन लट् लकारस्य प्रत्ययं योजयामि तर्हि तिप्तझी सिप्तस्थ इति आगच्छन्ति खलु भू प्लस लट् इति स्थीयते लट् स्थाने लस्य स्थाने तिप्तझी आदेश अभवत् so last time we have seen लादेशः अस्माभिः पठितः खलु लडादेशः लिङ्गादेशः तर्हि युडादेशः एतादृशः आदेशः अस्माभिः पठितः तर्हि what is the striking similarity between or dissimilarity between sarvadhatuka and ardhadhatuka lakara so when we are putting a pratyaya before a dhatu the dhatu sees the pratyaya directly bhu plus tip there is nothing in between when the kartari we put a kartari shap but in the first tense there is a bhu plus tip but in case of a ardhadhatuka lakara there is always a lakara vikran pratyaya coming before the tip. For example, in a lut lakara there is a sya, or in the lut lakara there is a tas, lung lakara chli or sich, or ashir ling lakara there is a yasut or itedashaha pratyayah santi. So the dhatu is not seeing that lakara pratyaya directly. It has been blocked by the lakar vikarana pratyaya. So in those lakaras in which dhatu cannot see the ting pratyaya directly are called sarvadhatuk lakaras. And in those lakaras dhatu cannot see the ting pratyayas directly are ardhadhatuk lakaras. But we are written Gana Vikarana is different thing. But here
when we are doing the prakriya, when we are doing a lrit lakarasya prakriya, bhu plus tip, but tasmat purvam sya pratyaya agacchati. Bhu plus sya plus tip. Okay, so it's not seeing the ting pratyaya directly. Ting is a sarvadhatuk pratyaya, kalu? Ting shat sarvadhatukam. So if it is sya, it's not sarvadhatuk pratyaya, it is an ardhadhatuk pratyaya. Tas is an ardhadhatuk pratyaya. Sich is an ardhadhatuk pratyaya. So it is not seeing the sarvadhatuk pratyaya directly. But in 4 lakaras, let, lot, ling and vidhiling, it directly sees the sarvadhatuk ting pratyaya. And so these 4 lakaras are called sarvadhatuk lakaras. And balance 6 are ardhadhatuk lakaras. Understood? अवगन्तुं शक्नुवन्ति पुनः वा? एकवारं वदतु महोदय, पुनः एकवारं वदतु। यस्यां प्रक्रियायां धातुः तिङ् अथवा षित् प्रत्ययम् अथवा तिङ् प्रत्ययस्य द्रष्टुं न शक्नोति, दर्शनं न भवति साक्षात्, मध्ये लकार विकरण प्रत्ययः आगच्छति। लृट् लकार अस्ति अथवा लृङ् लकार अस्ति, तत्र स्य इति विकरण प्रत्यय, स्य इति लकार विकरण प्रत्ययः भवति। लुङ् लकारे च्लि प्रत्ययः भवति। तत्र आशर्लिङ् लकारे यासुत् इति प्रत्ययः भवति परस्मैपदी। तर्हि एतादृशः आर्धधातुकप्रत्ययः आदौ भवति, अनन्तरं सार्वधातुकः भवन्ति। So first the dhatu sees the first ardhatu pratyaya and not the sarvadhatu pratyaya. And for him, for the dhatu itself, he said, see, this is the ardhatu pratyaya, so I have to follow the ardhatu prakriya, and accordingly I will call myself as ardhatu lakaraha. But in the first 4 lakaras, when he can directly see the ting pratyaya, it is called sarvadhatu pratyaya. Kartari shap we do, but it's only in case of a kartari, not in case of a karmani or bhave, isn't it? So why to that? What we have learned so far was pratyaya, sarvadhatu ardhatu pratyaya. Now why the sarvadhatu lakara and why ardhatu lakaras? अवगच्छन्ति वा? आं महोदय, धन्यवादः। अस्तु, इदानीं कोऽपि प्रश्नः न स्युः खलु? What is an ardhadhatuk lakarah? This lat, lot, lung and vidhini are sarvadhatuk lakaras. All rest are ardhadhatuk lakaras. Can anyone tell me what are the 10 lakaras? Hastam punya vadatu. Vanishil again. Adav vadatu. Unmute bhavatu. Lat, lung, Don't. We have already identified as teeth and git lakaras, right? So okay, first okay. teeth and then git. Don't see the books now. Don't see the books. No. We Stop video and then. we have to use our fingers. Okay. 2 types of lakaras, tit lakara and git lakaras. Okay. And we have already learned the Maheshwar Sutrani, I, U, Rilrig, A, Om. So identify. La, lat, then a, E. Lit, then a, I, U. Lut. A, I, U, R. Then lut. Then late, eight, and lot. There are 6 tit lakaras. Okay. Now git lakara starts from I, U. Lung. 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 Git lakaras. Lung. Lung, ling. Lung and lung.
एंड ड्रुंग। लृंग लृंग। एक साथ में सब मत बोलिए। वाणी श्री भगिनी प्लीज आप कॉन्सेंट्रेट करिए। ओके, सो देर आर टू टाइप्स ऑफ लकारास, राइट? टित लकारा एंड गित लकारा। टित यस्य टकारस्य इति संज्ञा अभूत्, गित यस्य ङकारस्य इति संज्ञा अभूत्। लंग लकार में हम लोग नकार की संज्ञा करते हैं, तो गित लकार। लट् लकारे वयं टकारस्य इति संज्ञा कुर्मः, अनेन टित् लकारः। षट् टित् लकाराः सन्ति, चत्वारः गित् लकाराः सन्ति। तस्य नामानि कथं भवति? जस्ट टू रिमेंबर, इट इज नॉट इन फिक्स्ड ऑर्डर, just but to remember the lakaras. A, I, U, R, A, O. Start with the Lat. tit lakaras. Lut, lit, I, U, lut. Then I, U, Ru, R, A, O. R, Rut, R. lot. Then I, A, I, U, Ru, Ru, A, O. A, late, and then lot. अवगच्छन्ति? षड् आम्. टित् लकारः. Now गिन्त् लकारः. चत्वारः गिन्त् लकारः. A, I, U, A. A, I, U and R. Lut, lut. lit, लंग lung, क्षम्यतां अस्तु. lung, lot, I. lit, लोट् लिङ्. पुनः आगच्छति. ling, lung, ling, Don't confuse. हाँ. Lung, लिङ्, लुङ् lung, lot. कुतः लोट् आगच्छति? No, So you no. separate between the takarah and Okay. gakarah. Okay, we have completed the 6 takarah or tit sangyakaः. Now what we are counting is the it lakara yasyante gakara bhavati. So lung, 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 then then a, I, U and R. 4. lung. A is lung, Lung, ling, ling, lung, lung, lung and lung. Okay. So because late lakara is not used in the local parlance, so we are Vedas. not using late. But ling lakaras are of 2 types, so vidyaling and ashirling. आशीर्लिङ्ग. Well, because we have seen that linga shishi iti sutrena ashirling lakarasya ting pratyayah ardha dhatukaha bhavanti. So the balance vidyaling lakarasya ting pratyayah sarva dhatuk sangyakaha. Mahodaya, lit abhi arva dhatu. Ardha But dhatu. git lakar, because we have diverted this ling lakar into 2. One is a sarva dhatu, one is an ardha dhatu. And one we have removed one from the tit lakara called late. So total will be 10 lakaras. We have removed late and we have added vidhiling and ashirling out of 2. Right. Okay. So धन्यवादः. विकरण प्रत्ययः कुतः आगच्छति, कुत्र भवति? इदानीं पुनः एकवारं तस्य प्रक्रियायां गच्छामः. यत्र सार्वधातुक प्रत्ययः भवन्ति कर्तरिवाच्ये गणविकरण प्रत्ययः आगच्छन्ति. कर्तृवाच्ये कुत्र कर्तरिवाच्यं भवति? मैथिली भगिनी. धातवः द्विधा विद्यन्ते खलु? 2 types of धातुः. Which types? Dhatus are of 2 types. 2 types. Yes. Which are 2 Yeah. types? Parasmaipadi dhatu, Atmanipadi. This No. is the Not that. pada vivaran. Pada vivaksha. Okay. One is a sakarmaka dhatu. Sakarmaka, and akarmaka. dhatu. Sakarmaka and akarmaka. We are just revising the last classes portion. So Sakarmaka dhatu. and Dhatu bhyoho. akarmaka. So sakarmaka dhatubhyah कर्तृवाच्ये भवति तथा कर्मणि वाच्ये भवति.
ओके एंड अकर्मक धातुभ्यः अकर्मकधातोः भावे प्रयोगे केवलं भावेन कर्तरि तु भवति एव। अस्तु फलं पतति हम्म, फलेन पत्यते, फलं पतति इति कर्तरिवाच्यं, फलेन पत्यते भावे प्रयोगः। हम्म, कर्तरि भावे द्वयोः इन केस ऑफ सकर्मक धातवः कर्तरि तथा कर्मणि हम्म, प्रयोगः भवन्ति। इन बट इन समटाइम्स आई गिव एन एग्जांपल, खादति, खाद धातु अस्ति, सामान्यरीत्या स सकर्मक धातुः। किं खादति, ओदनं खादति, किं पिबति, दुग्धं पिबति, क्षीरं पिबति। परंतु यदा अहं वदामि सः खादति, कर्मफलस्य कर्मपदस्य विवक्षा मम नास्ति, तस्मिन् समये सः धातुः सकर्मक धातु सत्यमपि अकर्मक भवति। कर्मपदस्य विवक्षा मम नास्ति, सः खादति एव, सः पिबति एव। किं पिबति किं खादति मम कृते तस्य प्रयोजनं नास्ति। प्रश्नः There is our option that we will use a karma padam or not in case of a sakarmaka dhatu. He eats. We don't want to specify whether he eats a rice or a bread or some sort of a mithai or cake. Just he eats. But the dhatu khadati is a sakarmaka dhatu. So you have an option of adding a karma padam. But in case of dhatus which cannot have a karma padam, saha hasati, kim hasati न जानीमः, सः शेते, किं शेते वयं न जानीमः। स यस्य क्रियापदस्य, यदा वयं क्रियापदं प्रश्नः पृच्छामः, किम् इति प्रश्नं पृच्छामः, तर्हि यस्य उत्तरं न प्राप्नुमः सः अकर्मक धातुः। किं प्रश्नस्य उत्तरं यदा वयं न प्राप्नुमः स धातुः अकर्मकः भवति। मम विवक्षा स्यात् वा न स्यात्, सः खादति, किं खादति एतस्य प्रश्नस्य उत्तरः स्यात् खलु। There is a possibility of getting the answer of kim khadati, kim pibati, but there is never a possibility of kim shete, kim hasate, न भवति। किं हसति, किं शेते, किं भवति, किम् अस्ति, किम् अस्ति कदाचित् भवति कर्ता रूपेण भवति, कर्मपदं नास्ति। महोदय अत्र शयति लाइक शेते शेरते कदा शेरते एतत् कर्म न शेते शयाते शेरते कालनिर्णयेन न इट इज अकर्मक धातुः। यदा शेते शेते इट्स आत्मनेपदी रूपाणि भवन्ति, कदा शेते, बट इट इज नॉट अ किं शेते। कालवाचक भवति, कथं शेते भवति, किं शेते इत्यस्य उत्तरं न प्राप्नुमः। किं यदा भवति तर्हि द्वितीया विभक्तौ उत्तरं भवति खलु। द्वितीया विभक्तौ भवति चेत् कर्मपदम् आगच्छति। सः किं खादति, सः अन्नं खादति, सः फलं खादति, सः मिष्टान्नं खादति, ओदनं खादति, द्वितीया विभक्तौ स्यात्। परन्तु सः कथं खादति, हस्तेन खादति मुखेन खादति, चमसेन खादति भवितुं शक्यते, परन्तु अत्र द्वितीया विभक्तो नास्ति, तृतीया भवेत् करणरूपेण। अस्तु, तर्हि यत्र कर्तरिवाच्ये तथा कर्मणि वाच्ये सकर्मक धातूनां प्रयोगः भवति। लः कर्मणि च भावे च कर्मकेभ्यः इति सूत्रम्। तर्हि विकरणाः द्विधा भिद्यन्ते, गणविकरणाः तथा लगारविकरणाः।
गणविकरणः सार्वधातुकप्रक्रियायां कर्तरिवाच्ये आगच्छति। कर्मणि वाच्ये तो केवलं यक् प्रत्ययस्य प्रयोजनं भवति। तथा इत्युक्ते यकारस्य उपयोगः भवति। आम्, यक् प्रत्यय ककारस्य संज्ञा भूत्वा यकार एव अवशिष्यते। गम्यते, खाद्यते, तो यकारः आगच्छति, यक् प्रत्ययस्य यकारः। अस्तु, इदानीं यत् पूर्वम् अधीतम् एतावत्पर्यन्तं किमपि शङ्का अस्ति वा? कापि शङ्का अस्ति खलु? लकाराणां प्रयोगः कदा भवति वयं ज्ञातवन्तः, वर्तमाने लट्। तर्हि लङ्लकारस्य प्रयोगः कदा भवति? कोऽपि वदति वा? लङ्लकारस्य प्रयोगः सामान्यभूते न अनद्यतन भूतकाल, सामान्य भूतकाल, लङ् लकारः सामान्यकाले। अनद्यतन भूतकालः लङ्लकारः, सामान्य भूत लुङ् लकारः। लुङ् लङ् लिट् लिट्, परोक्षे लिट्। and to bhavishyakala lut and lit. lut and lit. इदानीं प्रक्रियायां वयं प्रवेशामः। अत्र पश्यन्तु, यदा विकरणप्रत्ययाः द्विधा विद्यन्ते, गणविकरणानां यदा पश्यामः वयं, तर्हि भातिगणस्य शप् विकरणः भवति। Originally, Panini had not told any vikarana pratyaya for two ganas called Vadigana and Churadigana. So, Kartari shap iti sutrena etau ganau Kartari shap ityukte shap vikarana pratyaya prapnuvati. कर्तरि शप् इत्यनेन वादिगणस्य करणप्रत्ययः भवति शप्। अदादिगणस्य अपि शप् भवति, तस्य लुक् भवति। जुहोत्यादिगणस्य शप् भवति, तस्य शु भवति। दिवादिगणस्य शन् प्रत्ययः भवति, करणप्रत्ययः। दिवादिभ्यः शन् इत्यनेन। स्वादिभ्यः श्नुः इति गण। उदादिभ्य शः, रुधादिभ्य श्नम, तनादिभ्य उहु, क्रियादिभ्य श्ना, चुरादिभ्य निच तथा शम। चुरादिभ्यो निच, this is a long sutra, satyapa papa tula lashma, and then last comes चुरादिभ्यो निच। उ प्रत्ययं विहाय सर्वे विकरण प्रत्ययाः सार्वधातुकाः सन्ति। तत्र उ तनादिभ्य उ इत्येव आर्धधातुक प्रत्ययः भवति, अन्ये सर्वे सार्वधातुकाः सन्ति। केन कारणेन सार्वधातुकाः सन्ति वदति वा? Because they are shit pratyayas. Please keep it in mind, pit pratyaya will come later on. Don't confuse between shit and pit, okay? First, we have to identify shit pratyaya and then the pit pratyaya. Yasmin pakarasya itsanya bhavati yada shap iti asti. Halantyam iti sutrena pakarasya itsanya bhut. Tari saha vikarana pratyaya kevalam a iti avashishyate. Now, mind the difference between shap and shaha. Shap and shah. शकारस्य इत्संज्ञा भवति, तालव्य शकारस्य केन सूत्रेण भवति वदतु? अशक् वदति ते। सो शकारः गच्छति, किम् अवशिष्यते? अवशिष्यते। अत्र आदौ आदिगणस्य शप् विकरणे पकारः अपि गच्छति, तर्हि तत्रापि अ इव अवशिष्यते, अत्रापि अ अवशिष्यते। अनयोः मध्ये को भेदः? सुदादिगणे पकारः नास्ति,
पित् नास्ति, नास्ति। अपित् अस्ति। भ्वादिगणे तु पित् अस्ति अत्र, अतः एव गुणस्य कार्यं सम्भवति अत्र। गुणकार्यं भवति. So we have to identify the vikarana pratyayas first, whether it is a shit or sarvadhatu, and then we have to identify whether it is a pit or not. For example, shan is a shit pratyaya but not a pit pratyaya. Shna is a shit pratyaya. Shit means sarvadhatu pratyaya. But apit pratyaya. अपित् गुण संज्ञकः नास्ति, गुण वृद्धि न भवति. भवति न भवति. Will come later on, but suddenly as Bhagini has questioned it, so I just put it. We are gradually come towards it. What is the usage of pit pratyaya? So ting pratyaya. So all these lakara pratyayas are called ting pratyaya. Lakarasya sthane ting pratyayah bhavanti. So tiptas jhi ite ladeshaha syuh. Someone is marked over here, isn't it? Yeah. I am sharing and resharing it. How is it possible? I don't know. But someone is marking Bhagini, when you are using a mobile now, when you are trying to keep your hand on that, you can make a marking in the presentation. Oh. When especially in a mobile, when we try to point it and we keep your finger on it, then no, like there is a thing, 3 dots, and then make us go to slide, and then they'll change. We can zoom it. I zoom it. That time it doesn't happen. touch screen, because there is an option to write. Yeah. See, there is a pen option. No, if you touch that and do that, you can draw lines. Okay. Somebody might have without knowledge. That much I don't know. So काराणां स्थाने अस्तु महोदय किञ्चित् जूम् करोतु न. बृहत् करणीय वा? न दृश्यते सम्यक्तया. Always request kinchit voice also, if you can slightly increase your tone. My voice is little bit by default is very low. Anudatah bhavat. अस्तु तर्हि लस्य स्थाने भू प्लस लट् आगच्छति खलु. When we are using lat lakara, वर्तमाने लट् इति सूत्रेण अस्माकं विवक्षा अस्ति लट् लकारस्य प्रयोजनं कुर्मः. तर्हि भू प्लस लट् इति स्थिते लस्य स्थाने लकारस्य स्थाने तिप्तझि एते प्रत्ययः विधीयन्ते सर्वदा. लस्य स्थाने एते प्रत्ययः विधीयन्ते. So these are ting pratyayas. तिप्तझि सिप्तस्थ मिप्वस्मस् तातां च हा साथां त्वम् इद्वहिमहि एते लादेशाः स्युः. Why ladeshaha? We have understood last time, because every lakara after its sanya, whether it is lat, lot, ling, we do the it sanya of the antima varna, and the akara or ikara, the varnas which is anunasika varna, lat, lot, leet. So these are all anunasik swaras. So that also goes. Only lakara eva shishyate. सर्वे लकारः गम ल पठ ल, परंतु अस्माकं विवक्षा का लोट लकारे प्रयोगं कुर्मः अथवा लङ् लकारे प्रयोगं कुर्मः. तर्हि कथं वा वयं ज्ञातुं शक्नुमः यत् यस्य स्थाने के विकरणाः के प्रत्ययः भवेयुः. अतः लादेशः इति पाणिनिना उक्ताः. लकारस्य स्थाने ये आदेशाः भवन्ति ते लादेशाः. So लट् लकारस्य स्थाने ये प्रत्ययाः विधीयन्ते ते लडादेशः इति नाम्ना जानन्ति. लिङ् लकारस्य लडादेशः, लट् आदेशः, लुट् आदेशः, लिङ् आदेशः, लिङ्गादेशः,
लडादेशः, लेडादेशः, आशीर्लिंगादेशः, लृंगादेशः. So that makes all different pratyayas. So all 18 similar looking pratyayas, but all different pratyayas, depending on the lakaras. What is my vivaksha? Based on this, I will pick up those thing pratyayas and I will use it. So by default, all 18 pratyayas are different for each lakaras. 10 lakaras are different. The basic pratyayas are 18 tiptas jhi, sipthastha, vipasmas, tatam jha, has, atham tvam, it vahimahi. These are basic pratyayas. This 18 pratyayas, out of this 9 parasmaipadi and 9 atmanepadi pratyayaha. Astu, this tinga pratyayaha agachanti. So lat, lot, lang तथा विधिलिंग प्रत्ययः सार्वधातुकाः सन्ति. अन्येषां लकाराणां तिङ् प्रत्ययः आर्धधातुकाः सन्ति. This is based on the prakriya as I had just explained before, because it sees the dhatu sees the ting pratyaya directly. So it is sarvadhatuka, and if it does not see dhatu ting pratyaya or directly, something comes in between. It's called ardhatuka. So now the parasmaipadi lakarasya sthane ये प्रत्ययाः भवन्ति सर्वे प्रत्ययाः परस्मैपदिनः स्युः. By default, all the thing pratyayas are parasmaipadinah iti uchyante. Tha tasya vidhanam krutva tasya punah ekvaram vadati na evam nasti tanganavatmane padam. ये तंग प्रत्ययः तथा आन कृत प्रत्ययः भवति तेषाम् आत्मनेपदी इति आत्मनेपदी संज्ञकः भवन्ति. तंग प्रत्ययः तंगानावात्मने पदम. तंग प्रत्ययः. Where does tang? I have not seen tang. A shatru shanaj. This tang. Out of the thing, this tongue, it has been marked separate. Atmanepadi. Tongue starting from ta, ending with ga. Tang pratyaya. And there are two ana pratyayas called shanaj and kanaj. Shanaj and kanaj. After the it sangya, kanaj and shanaj. After these pratyayas, after the it sangya, it's called ana eva avashishyate. Ana. So after the it sangya, kevalam ana eva avashishyate. Anena kevalam atra ana iti adesha likitaha santi. By making ana, he has mentioned both shanaj as well as kanaj. So in the parasmaipadi, there is a kwasu pratyaya. In atmanepadi is kanaj pratyaya. Lit lakara. Lit lakarasya sthane. Lat lakarasya sthane shatru pratyaya tatha shanaj pratyaya bhavanti. Lit lakarasya sthane kwasu tatha kanaj pratyaya bhavati. Pratyayau bhavatah. So out of these 9 pratyayas, or see, tasya tingas trini prathama madhyama uttamaha. These are prathama purusha, madhyam and uttama purusha. Tani ekvachana, dvivachana, bahuvachanani syuhu. So these 3 horizontally are called prathama purusha, madhyam purusha and uttama purusha. And again the 3-3-1 is called ekavachana, dvivachana and bahuvachana. Then yasmat upapade is called samanadhikarane. So the middle line is always yashmad upapade agacchati. Yushmat shabda. Yada kevalam yushmat shabda eva bhavatu. Uktam cha anuktam cha. Whether it is spoken explicitly or not. Gacchasi athava tvam gacchasi. Whether or not I have spoken tvam, it always
refers to the Madhyam Purusha, second line. Tvam, Yuvam, Yuyam. Yoyam. Madhyam Purusha eva. Then Asmaduttamaha. Uttam Purushe Asmad Shabda eva agacchati. Aham, Avam, Vayam. Vayam. So 2 out of the 3 blocks have been fulfilled by Asmad and Yushmad. Yushmad. Or Yushmad and Asmad. Yushmad and Asmad. एतान् विहाय केवलं प्रथम पुरुषः एव अवशिष्यते। सर्वनाम सर्वे शब्दाः सर्वे भगवान् इति शब्दस्य आरम्भं करोतु तर्हि ये बालकः प्राणिनः प्राणी अपि भवति खगः भवति यत्किमपि भवेत् सर्वनाम भवति कुक्कुरः भवति शुनकः भवति सर्वे प्रथम पुरुष एव आगच्छति। भवान् इति शब्दः अस्ति खलु भवान् करोतु इति भवेत् भवान् गच्छतु इति भवेत् यतोहि मध्यम पुरुषस्य विवक्षा अस्ति। त्वं गच्छ गच्छ परंतु what we say गच्छसि if I am talking front to face with you गच्छसि but what we have been told in our Sambhashana Varga that to give a respect to someone you cannot say Tvam Gaccha or Tvam Gacchasi, you say Bhavan Gacchatu iti. But when your meaning is the same, I am talking to my second person, the person who is just in front of me, but I cannot say Tvam Gacchasi or Tvam Gacchatu, no, or Bhavan Gacchasi, no, it has to be Bhavan Gacchatu. Mahodaya, if I may interrupt, one of my Pravesha teachers, he used to tell in Sanskritam this, it's nothing like with respect, without respect, everything is the same. If you want to, if you feel, he's Kalidasa as used in our stotras also, Bhagavana Tvam Agacchi, Tvam, whatever in Tvam is there. So he used to tell Kripaya, use a Kripaya if you are not comfortable, use Kripaya if you want to use it. Or you can use in a Bahuvachanam. You can use in a Bahuvachanam. So if you want to give more respect to the guest of honor, if you are in an assembly, you have invited a guest of honor. So Bhavantaha, not in the Bahuvachana Rupena eva bhavati. Okay. किन्तु महोदय अस्माकं वार्ताव्यवहारे अपि एतावदेव आवश्यकं नास्ति त्वमिति वक्तुं शक्नुमः तस्मिन् अपि मानार्थः अस्ति। अनयोः मध्ये भेदः कोऽपि नास्ति यत् अहं भवतः तिरस्कारं करोमि इति नास्ति। एवं नास्ति न किमपि नास्ति परन्तु एवं करणीयं मध्यम पुरुषे सर्वदा त्वं युष्मत् शब्दस्य एव प्रयोगः भवेत् इति तु वैयाकरणाः एव वदन्ति। So there is apparently no difference in Bhavan and Tvam, except that in the Bhavan it will be used in the Pratham Purusha, Tvam in the Madhyam Purusha. Okay, Sheshe Prathamaha. So first in the case of Chayanam, when we are using our Dhatu, when we are making a Tiganta Padam, so what are the steps we have to go through? Dhatoh Chayanam. Kasmin Gane Dhatuh Vidyamana Asti Saha Asmapi Gnatavyam. Aupadeshika Swarupe Kasmin Gane Asti Tasya Ganasya Vikarana Pratyasya Gnanam Api Avashakam Bhavati. Ita Sarvadhatukam Bhavati Athva Kartari Vachya Bhavati. Dhatau Itsanya Tata Satvadi Karyani Karanyani. Itsanyaya Sutrani Manasi Santi va? Mahodaya, Kinchit Manasi Asti. Upadeshe Jananasikayit Halantyam Na Vibhaktau Tusmaha and then Adir Itudavaha and then
lashakva, aha, lashakva tad. shah In between I have left pratyayasya something. In shah between I have pratyayasya shah pratyayasya, and then lashakva tadite. there is one more left in between. Tutu. Chutu. No, Chutu. chutu. This and then tasya lopaha. Lakshakva tadite and then Lashakvatadite. tasya Lashakva lopaha tadite. and tasya lopaha. Okay. Bharti Bhagini, bhavati apapi vadatu ekvar. उपदेशज अनुनासिक इत् हलन्त्यं न विभक्तौ सुष्मः अनन्तरं सः प्रत्ययस्य आदिर्हि चुडवः आदिर्हि चुडवः शः प्रत्ययस्य अनन्तरं चुटु न चुटु ह्रस्व दीर्घ उकार चुटु इति चुटु न द्विवचने चुटु इति आदिर्हि चुटु हो गया लशक्वदन्तिते लशक्व तद्धिते तस्य लोपः अस्तु तर्हि सत्त्वादि कार्याणि चत्वारि कार्याणि आसन् खलु तेषां सूत्राणि मनसि अस्ति वा भवानी भगिनी विहाय भवानी भगिनी मा वदतु अन्य कोऽपि प्रयत्नं करोतु इति मम प्रार्थना मास्तु आज्ञा ददातु आज्ञा अहं दातुं न शक्नोमि सर्वे गुरुवर्याः सन्ति गुरुसदृशाः एव किन्तु भवन्तः शिष्याः शिष्याः भवेयुः महोदय अहं प्रयत्नं करोमि करोतु धात्वादेः शः सः उत्तमं नो नः इदितो नुं धातोः उपधायाञ्च उत्तमम् उपधायाञ्च. See, this is how you should study. She has recently joined. She recently joined and she recently caught up. अहं वदामि वा? हाँ, वीडियो उद्घाटितं तर्हि वदतु. पुगन्तलघुपदस्य च इति सूत्रं? न इति पुगन्तलघुपदस्य इति गुणकार्यस्य सूत्रमस्ति, विधिकार्यमस्ति. अत्र सत्त्वादि कार्याणि यदा भगिन्या उक्तम् उपदा दीर्घः उपदा दीर्घस्य सूत्रं किम्? So starting from धात्वादेः शः सः धातोः आदि यदा धात्वादे नो नः तथा धात्वादे नो नः इदितो नुं धातुः धातोः तथा उपधायाञ्च. Now what does that signify? चलो बोलो आप, अभी रिवीजन हो रहा है आपका अभी. I don't know this sutram, Mahodaya. क्यों? Why? I have taught the sutram when I finished the itsanya. धात्वा देहेशः सः णो नः then idito num dhatoho उपधायाञ्च. No one remembers धा प्रत्ययस्य आदौ मूर्धन्यषकारः भवति तस्य अथवा धातोः धात्वादेः शः सः अस्ति खलु. तर्हि प्रत्ययस्य नास्ति खलु महोदय, धातोः एव. धातौ अहं वदामि वा महोदय? इदानीं वदतु. धात्वादेः शः इति सूत्रं किं वदति इत्युक्ते यदि धातौ आदिमवर्णः षकारः अस्ति चेत् तत् षकारः मूर्धन्यषकारः. मूर्धन्यषकारः. आम्,
मूर्धन्यचकारः अस्ति चेत् तद् शकारः सकारः इति परिवर्तनं भवति। अनन्तरं नो नः इति अस्ति, तस्य मूर्धन्यषकारस्य दन्तसकारे परिवर्तनं भवति। दन्तसकारे परिवर्तनं भवति। क्षम्यतां। तादृशमेव नो नः इति सूत्रमस्ति। तदपि धात्वादेः यदि मूर्धन्यणकारः अस्ति चेत् तस्य नकारस्य मूर्धन्यनकारस्य नकारः परिवर्तनं भवति। अनन्तरं इदितो नुम् धातोः इति अस्ति। अत्र किम् अस्ति चेत् इदित् धातवः सन्ति चेत् अत्र धातोः नुम् आगमः भवति इति अस्ति। मैथिली भगिनी एक निमिषं, मैथिली भगिनी किं नाम इदितः धातवः? What are idita dhatavah? I am a little lost here, Mahodaya. I will go through it again, come back next class. अच्छा, वाणीश्री भगिनी। अहमपि न जानामि, परन्तु इदितो means it इत यस्य सः इदित्। यदि धातवः इदितः सन्ति तेषु नुमागम भवेत्। यदा वदि इति धातु अस्ति, वदि, तर्हि धातोः रूपं किं भवति? वन्द खलु। अत्र वदि इति स्थाने वद इति आवश्यकं। केन कारणेन नुमागम अभवत्? इदितो नुम् धातोः अनेन सूत्रेण नुमागम जातः। इकारः अस्ति चेत् इकारस्य इत् संज्ञा भूत्। ह्रस्व इकारस्य अनुनासिक इकारस्य, it is meant that it is not dirgha ikarasya, only hrasva ikarasya sanya, and that is anunasika definitely. So okay. What comes after that in between the you and the numagama? Vand. Numagama before and so the adesha. So this is an agamaha. Agamaha. Kidrishaha agamaha. In between. No, not in between. You have to identify the agamaha. There are three types of agamaha. Three types of agamaha. अन्य छात्राः मम कीदृशं पठन्ति इति अपि मया ज्ञातव्यं भवति खलु। वन्द इत्युक्ते वकारः पूर्वमस्ति, तस्मिन् वकारस्य अनन्तरम् अकारः अस्ति। न what I have asked this is नुमागम इति उक्तं। तर्हि मया पृष्टम् अत्र आगमः भवन्ति इति। आगमः त्रिधाः आगमः भवन्ति। हाँ, तित् कित् मित्। इदानीं कीदृशः ते आगमः? तित् कुत्र स्थाप्यते? इत्युक्ते मध्ये न, मध्ये नास्ति, मध्ये एवं नास्ति। There is nothing called मध्ये. उपधावर्णः। No. वेदचोन्त्यात् परः अन्तिम अचः परे वद इति धातु अस्ति। तर्हि वकार अनन्तरं योऽयम् अकारः अस्ति, वकारस्य अनन्तरम् अकारः एकमेव अच अस्ति अत्र स्वरः, तस्मात् परः एव स्थाप्यते। यदा एकमेव स्वरः अस्ति, सः एव आदि सः एव अन्तः खलु। तर्हि सूत्रं किं वदति? मिदचोन्त्यात् परः अन्तिम अच् परे मित् धातवः यदा मिदागमः भवन्ति तर्हि अन्तिम अच् परे स्थाप्यते। तित् आगमः भवन्ति तर्हि आदौ भवति। कित् आगमः भवन्ति चेत् परे भवति। I have taken 20 classes and you have still forgotten everything. महोदय, तदेव अहं वक्तुं प्रयत्नं करोमि। No. I want my student to be very frank and honest and participating in the class. We all make mistakes.
Okay, it is not that I am 100% sure. By default, or by even if I'm not intent to say something, it happens, slip of tongue. But I know we all know that. But sometimes I have to prompt you to get the things out of you. Shamyata Mahodaya, we No are question even of- slower than the Kurman, even slower than the. So ultimately, the Kurma won the race, right? In place of a rabbit. So it is We are better not to even walk Kurma. steadily. We Yeah, are a it's- sloth. In English, that are very sloth. Like, there is an animal which It's okay. does very slowly. We are like that. We'll Okay, get then- it after some time. No, it's okay. Perfectly all right. So far as you know it, Ah. I don't have any mother. Yeah. Let the classes go for one more year. I don't mind. Okay. So Nomagam and अन्तिमे Upadhadiri. अस्ति उपदा दीर्घ इति अस्ति अत्र सूत्रमस्ति उपदायां च इति तत् किं वदति इत्युक्ते यदि धातोः उपदा पूर्व वर्णः हल् वर्णः अस्ति अन्तिमवर्णः हल् वर्णः भवेत् उपदा रेपः वा वकारः वा अस्ति चेत् तद् उपदा हरे इति अस्ति किल रेपात् वकारात् पूर्वम् इक्वर्णः अस्ति चेत् तत् इक्वर्णस्य वृद्धिः भवति दीर्घः भवति क्षम्यता दीर्घः भवति ह्रस्व इकारस्य दीर्घः भवति उदाहरणं पश्यामः चेत् कुर्द् इति धातुः अस्ति अत्र आनुपूर्विका इत्युक्ते ककारः रेपः उकारः क्षम्यतां ककारः उकारः अनन्तरं रेपः अन्तिमे दकारः इदानीं उपदा किम् अस्ति इत्युक्ते उकारः इति श्रूयते किल रेपात् पूर्वम् उकारः इति श्रूयते तद् दीर्घं भवति चेत् कूर्द् इति भवति लटिलकाररूपे कूर्दति इति लट्लकाररूपं निष्पन्नं भवति तदेव अत्र तस्य सूत्रस्य विवरणम् इति अहं मन्ये उत्तमम् साधु वा महोदय महोदय किञ्चित् स्पष्टं करोमि तत्र यथा भगिन्या उक्तमासीत् उपधायाञ्च इति सूत्रं किं वदति तथा धातुः हलन्त अस्ति धातुः हलन्त स्यात् फर्स्ट कंडीशन धातु शुड बी हलन्त तस्य उपधायां किं भवतु त्या धातुः अस्ति एट द रेफ वकार रेफ अथवा वकार एंड पूर्वे हाँ हलन्तः पूर्वे रेफ वकार स्यात् एंड इक वर्ण इन द तस्मात् पूर्वं तस्य उपधायां. So here she gave an example of ur or kurd dhatu ka u ra and da dakaranta halant dhatu asti இதெல்லாம் சேர்த்துக்கோங்க தொடக்கத்தை तस्मात् पूर्वं रेफ अस्ति அங்க முடிச்சு விட்டார் போ அங்க போய்க்கோ अनन्तरं वार्तां करोतु तस्मात् रेफात् पूर्वम् इक् वर्ण अस्ति इकार तत्र उकार अस्ति इक् वर्णः अस्ति तस्य इक् वर्णस्य दीर्घादेशः भवति महोदय अत्र उकारः अस्ति न ऊर्ध्व इक् वर्ण इ उ रिल् ऋ इक् वर्ण केवलम् उकार एव न इक् वर्णः. So she gave an example of ukara. She gave an example. What is tell me? Mrudu will become mardha. This mardha is a vruddhi. Vruddhi, okay. So then halantam it is mrud. Oh, it is not halantam. It is not a repa. Repa. Okay. अवगत धन्यवाद.
वदतु न महोदय। था मैं वही भूल गया। ऊर्ध्वं दकारः हलन्त अस्ति, अन्ते तस्मात् पूर्व रेफ अस्ति। हाँ, आदौ किं भवति? 3 conditions have to be there. Dhatu should be halant dhatu, ending with a consonant. So upadhayam repha अथवा वकार भवतु. So अत्र दकार पूर्वे रेफ अथवा वकार भवेत्. तस्मात् पूर्वम इक् वर्णः भवेत्. इक् वर्णः either ई उ र अल् र. आम् आम् आम्. इक् वर्णः भवेत्. I don't haven't said ikarah. Ik varna. So then this ik varna will be dirgha. एवं वा? अस्तु अस्तु. तर्हि कूर्दस्व अस्ति तर्हि दीर्घ भविष्यति. हाँ, कूर्द अत्र कूर्द इति धातु अस्ति, परन्तु तत्र रूपं भवति कूर्द इति भवति. कूर्दते इति. अवगतम्. धन्यवादः महोदय. बहु श्रमः कृतवान् मया कृते. इदानीं स्क्रीन् शेरिङ्ग् भवन्तः सर्वे द्रष्टुं शक्नुवन्ति खलु? आम्. So after the chayanam of dhatu and finishing the it sanya and upada dirgha numagam, then we go on to select the lakara. Asmakam vivaksha ka iti. Very vartamane late, bhutkale lang lung तथा lit. भविष्यत् काले लुट तथा लृट भवतु. अथवा यदा भाव प्रकटीकर्तुं लोट लकार लिंग लकार आश्रित लिंग लकार तथा लृङ् लकाराणां चयनं भवतु. तस्मात् पूर्वं कर्तरिवाच्ये अथवा कर्मणि भावे वाच्ये भवतु इति अपि अस्माकं विवक्षा स्यात्. It is all our choice. What do we want to express? Once we have decided that I want to use gacchati, let's take an example. So I have selected a dhatu which is called gamru. Gamru, it is a dhatu. So first step is gamru tasya it sanya. So anunasika ऋकारस्य it sanya jata. Gam eva avashishyate. Okay, do I need to write down here or you know? So gamro iti anunasika lukar asti tasya it sanya jata. Gam eva iti avashishyate. Now we start with our journey with the gam dhatu. So we first have to identify that this particular word which I am trying to use in a prakriya is a dhatu, because in this pratyaya, what we are called pratyayaha parascha then dhatoho. Dhatoho parha ye pratyayaha vakshante. Then ye pratyayaha from 3.191 onwards up to 3.4 some sutra 116 or 17, all sutras have been written to dhatu. All these are pratyayas are added to a dhatu. So it has to be placed after a dhatu. So gam plus la, gam plus lakarasya to lasya sthane आदेशः भवेयुः. लडादेशः लिंगादेशः. अत्र लडादेशः भवति. तस्य स्थाने तृप्तस्य सप्तस्थ इति तिङ् प्रत्ययानां विधानं भवति. तथा तिङ् प्रत्ययः भवति चेत् लकारः सार्वधातुक लकारः अथवा आर्धधातुक लकारः. यदा प्रत्ययः युज्यन्ते सः प्रत्ययः धातुं प्रश्नं पृच्छति. भवान् कस्मिन् गणे? यदा सार्वधातुकः सन्ति, भवान् कस्मिन् गणे विद्यमानः अस्ति?
दा धातुः वदति अस्मिन् अहं तु भवादिगणे विद्यमानोऽस्मि अथवा अहं तुदादिगणे विद्यमानोऽस्मि इति वदति। दा एवं वदति सति सः तस्य गणस्य विकरणप्रत्ययः अपि आगच्छति। कर्तरि शप् इत्यनेन शप् इति विकरणप्रत्ययस्य योजनं भवति कर्तृवाच्ये न तु कर्मणि वाच्ये। इदानीं यदा let me show you by giving an example, right? Niya prapane, one of my favorite dhatu, niya prapane iti dhatu. अत्र णीय इति ञकारस्य इत्संज्ञा जाता ञकारस्य तर्हि कीदृशः अयं धातुः वदतु। Now you identify the dhatu and you identify the prakriya. उभयपदी धातु चवर्ग पंचमाक्षरम्। हाँ, तर्हि ञकारस्य इत्संज्ञा जाता अनेन स्वरितहित कर्तृभिप्राये क्रियाफले अनेन सूत्रेण त्र उभयपदिनः प्रत्ययाः भवन्ति परस्मैपदी अपि भवति एंड आत्मनेपदी प्रत्ययः अपि प्राप्नोति। परन्तु यदा क्रियायाः फलं कुत्र गच्छति इति अस्माकं विवक्षा स्यात्। यदा क्रियायाः फलम् आत्मानं लभते तर्हि आत्मने प्रत्ययः भवेयुः। यदा परम अन्य कोऽपि लभन्ते चेत् परस्मैपदयः स्युः। माता पचति माता पचते। सो इदानीं इदं धातु अस्ति सत्वादि कार्याणि णो नः इति सूत्रस्य णकारस्य नकारः जातः नी इति धातु अभूत्। नी इति रूपः। णीय इति प्रक्रियायां वयं न शृण्मः। नी इति श्रूयते। सो नी प्लस लट् उपदेशे जनुनासिक इत्यनेन लकारस्य तथा हलन्त्यम् इत्यनेन केवलं ल एव अवशिष्यते। Now I am just asking you just a simple question. You should have caught me there and then when I was teaching you the Shakvatadhite. Why the lakara's sanya is not done? We say lat lakara takarasya sanya jata anunasik akarasya sanya jata lashakvatadhite atena sutrane lakarasya sanya kena karanena na jata. तत्र प्रत्ययानां कृते खलु लकारः प्रत्ययः एव तिङ् प्रत्ययानाम् उभय नाम अपरं नाम एव। अतद्धिते इति उक्तम् अस्ति तत्र अतद्धिते परन्तु लकार प्रत्ययाः तु तद्धिताः न सन्ति। आम् I think there is one class, there is one reason why that law doesn't go. I read it somewhere, I forgot. Sorry, ma. No, there is nothing, not a particular reason, because Panini wanted to keep that lakara. He does not want that should be an itsanya of lakara. Although lashakvatadhite ityanena lakarasya api sanya bhavati. Then what will be the shesha? That nothing will remain. Nothing. कार्यमेव न भवति। कार्यमेव न भवति। अनेन तेन सर्वत्र लकारः लकारः लकारस्य प्रयोजनं कृतं। परन्तु टेक्निकली लकारस्य अपि इत्संज्ञा भवेत्। अस्तु। So it was her vivaksha, his vivaksha to keep the lakara without itsanya. Astu. Idanim ni plus la. So now our vivaksha sheshat kartari parasmaipadyam ityanena परस्मैपद्यं पदानां वयं प्रयोगं कुर्मः अथवा स्वरित इत कर्तृभिप्राय क्रियाफले उभयपदी प्रत्ययः अथवा आत्मनेपदी प्रत्ययानाम् अपि प्रयोगं कर्तुं शक्नुमः. So this is the sutra which is called, which defines both. You can have sheshat kartari parasmaipadam or atmanepadam. इदानीं लस्य इति लकारस्य स्थाने तिप्तझि सिप्तस्थ इति लादेशाः विधीयन्ते.
लट् लकारस्य स्थाने तिङ् प्रत्ययानां विधानम् अभवत्. Now T and T. As soon as the T comes, he asks the question to the dhatu, Bhavan kasmin gane vidyamano asti? Then he identifies, well, aham bhadi ganasya prasamam dhatu, bhadi gane vidyamano asmi. Iti anena kartari shab iti default sutrena. Default sutra. Paninina na uktam. Bhadibhya shab iti na uktam. Kartari shab by default sutram asti. तेन कारणेन शपः तस्य प्रयोजनम् अभूत्. इदानीं पश्यन्तु धातुः कं पश्यति, तिङ् प्रत्ययानां प्रत्ययस्य अथवा शप् प्रत्ययस्य शप् प्रत्ययं पश्यति. अत्र पश्यतु, अत्र किञ्चित् पुनः इदानीं पश्यतु, अत्र नी अधिकं शप् अधिकं इ और ते. So dhatu, see what? Ting pratyaya or something other? If it is Ardha Dhatu, then it will see No, the. I'm just asking you to follow here. Does it see the ting pratyaya from here? It's looking at the Vikarana Pratyaya. प्रथमं तिङ् प्रत्ययः एव, No, no. तदनन्तरं No, विकरणप्रत्ययः खलु. Shap is a no. Vikarana Pratyaya. Sure. So dhatu sees what? Dhatu The first Vikarana see, for Pratyaya. example, this is my 3 fingers, okay? This is 3 fingers, I am keeping with this. First, there was no Vikaran Pratyaya, and so this is the dhatu, and this is the ting pratyaya. So dhatu could see the ting pratyaya directly. Yes. I have added a Vikaran Pratyaya. Now the dhatu is not able to see the pratyaya, ting pratyaya. So Vikaran Pratyaya. shapa comes in between. Lasya dhatu. Lasya Vikarana. vikarasya dhatu. Vikarana Vikarana Pratyaya Pratyaya comes एव. in. Vikaran Pratyaya comes in between. Ah. So now the Anga Sangya comes. Yasmat Halantyam. pratyaya vitis tadadi pratyayengam. Pratyayengam. Shapa. So shapa, we know the it sangya. So I'm not bringing the thing again and again. Shapa eva aeva avashishyate. But now my importance I'm trying to give is anga sangya. What is an anga or angam? Yasmat pratyaya vidhis tadadi pratyayengam. Pratyayengam. जिस प्रत्यय को विधान किया है उसके पूर्व में जो वर्ण समुदाय है उसको अंग संज्ञा होती है. अत्र पश्यतु, अत्र शपः अ इति विद्यमान अस्ति. अत्र तस्मात् पूर्वं न नकार इकार अस्ति. So this nakara and ikara both together will have a anga of shap or akara. Shap. Mind that, not the ti. This anga is only for the shap, Shap. not for the thing. Yes. Because it is been vidhanam, yasmat purvam vidhanam kriyate. So shapasya purvam vidhanam abhavat. So ni will be the anga for shapa only. So the first dhatu, the progress will be the anga sangya and anga karyam, which is very important. First the anga karyam comes and then the sandhi karyam. So we'll start from the anga karyam. So ni adhikam a adhikam ti or te. Now because shapa is a pit pratyaya, pakarasya it sangya jata. So as Bhagini had told, as and when there is a pakara or any pratyaya which has been marked as a pit pratyaya, so there it will affect a guna sangya or gunadesha. Two sutrams will be there. Sarvadhatuk ardhatukayoho. अत्र पश्यतु सार्वधातुक आर्धधातुकयोः एव लिखितम् अस्ति. And this is a सप्तमी द्विवचनम्. कस्य स्थाने विधानम् इति न जानीमः. किं करणीयम् इत्यपि वयं न जानीमः. Does it written anywhere सार्वधातुक आर्धधातुकयोः किं करणीयम् अस्माभिः?
न लिखितमस्ति, कस्य स्थाने इत्यस्यापि उदाहरणं न क्रियते। So we go to anuvrutti. We go 2 steps, 3 steps above what has been written, which is called anuvrutti. Anuvrutti that we get from the Purvatana Sutrani. For the example, and why will doing the it sanya, upadeshe aj anunasika itah, then halantyam, then upadeshe ita iti asmabhi kutrapi na drashtam. उपदेशे उपरितः सूत्रात् वयम् आनीतवन्तः, इत इति अपि उपरितः सूत्रात् वयम् आनीतवन्तः खलु। So we brought from the sutra before, उपदेशे अच अनुनासिक भवतु, it भवतु. So then हलन्त्यं, तर्हि उपदेशे अन्तिम हल it भवतु. So it was not mentioned anywhere. So by default, we got it from the sutra before that. So similarly here, sarvadhatuk ardhadhatukayoho itasmat purvam mider gunaha iti sutraha bhavati. Mider gunaha. So mid dhatoho guna bhavati iti likhitam asti. Tasya tasmat sutrat vayam gunaha iti svikriyate. Then we added gunaha. So when we have gunaha, we just add bhavati. So gunaha prathama vibhaktau asti. So yada shashti sthane yogaha yat kimapi karyam bhavati, saha shashti vibhaktau bhavati. यत् किमपि आदेशः भवति सर्वदा प्रथमा विभक्तौ भवति। यत् निमित्तं भवति, निमित्तं सप्तमी विभक्तौ भवति। इको यणचि इति सूत्रं वयं जानीमः। इकः यण अचि, अचि इति सप्तमी, अच् शब्दस्य सप्तमी। इकः षष्ठी, इकः स्थाने, इक स्थाने यण भवेत्। यण इत्युक्ते प्रथमा विभक्तौ आदेशः अस्ति, इक स्थाने यण भवेत्। तर्हि यणः प्रथमा विभक्तौ, परन्तु कदा भवति, कस्मात् कारणात्, अचि परे। यदा अचि भवति, अचि परे भवति, तदा इकः यण भवति, अन्यथा न भवति। दा सुधी उपास्य वयं लिखामः, उपास्य उकार भवति तस्य शुद्ध्य उपास्य भवति। यदा उपास्य न भवति तस्य शुद्धि एव तिष्ठति। तस्य सन्देहे अवकाशः अपि नास्ति, शुद्धि एव तिष्ठति खलु। यदा उकार अस्ति च शुद्ध्युपास्य भवति। Similarly here, सार्वधातुक आर्धधातुकयोः, तर्हि सार्वधातुक अथवा आर्धधातुक प्रत्यये परे गुण भवति। कस्य गुण भवति लिखितं नास्ति। तर्हि वयं कुत्र पश्यामः, सर्वदा गुणकार्ये अथवा वृद्धिकार्ये भवतु, सर्वदा इक् वर्णस्य एव भवतु। इको गुणवृद्धि इति सूत्रम् अस्माभिः पठितं। यद् कुत्रापि विधानं न क्रियमाणः अस्ति, तत्र सर्वदा एकस्थाने गुण अथवा वृद्धि भवेत् इति नियमः। So by default we have to find the ig varna of the previous dhatu or anga here. अत्र ईकारः दृश्यते, अत्र नकार ईकारः अस्ति। So this anga is अजन्त अंग। अच अन्ते यस्य सः अजन्तः। तस्मिन्नपि ईगन्तः, ईगन्तः, सॉरी इकारान्तः, सॉरी इकारान्तः, दीर्घ इकारान्तः। So ni will have a gunadeshah. So ikarasya guna किं भवति? एकार। So त्र एकारः नि ने इति भवति।
ne, a, and ti. So this change has been affected by a pratyaya. Hello, shapa is a pratyaya. So it has changed the dhatu prakriti. Dhatu, he has changed the dhatu. So pratyasya karane dhatau parivartanam bhavati. Now the pratyaya has lost its characteristics as a pratyaya. It is just a varna now. It can be used only once. The first characteristics he has used as a pratyaya, he made a changes to the dhatu or anga here. Now, ne, a, and ti. Which sandhi it will come? Echo yava yavaha. Oh, H pratyahar. A. Yavadesha. हाँ. अयादि संधि यान्ता वान्ता संधि तस्य सूत्रमस्ति एचो यवा यावः. एचः वर्णाः सन्ति. ए ऐ ओ औ ये वर्णाः सन्ति. तस्य अय आय अव इति आदेशः भवति. न और या अवशिष्यते. न या तर्हि अय इति अवशिष्यते खलु. अत्र अय भवति. सो अत्र ने इति स्थाने नय भवतु. अ तथा ति और ते. नयति और नयते इति फाइनल. So this is how we will be proceeding in dhatu when we do the prakriya. Now we understand, Mahodaya. Next class again we'll have doubts in the same. Sorry. Now it's very clear. Now it's very clear after you explained the anga. But when you ask, suddenly we are thrown out of balance. Let us do one more. वदतु भाति भगिनी. अत्र परस्मैपदी भविष्यति वा आत्मनेपदी भविष्यति तत् उभे रूपे भवेत्. उभे अपि भवति. तस्य कारणं किम्? स्वरित इत कर्तृभिप्राय क्रियाफले इत उभयपदी धातु अस्ति खलु. इत धातु अस्ति. स्वरित इत सो धातु को देख करके आपको मन इमीडिएटली प्रक्रिया का नॉलेज होना चाहिए. कैसे आप हम लोग ने पहले पढ़ा था अनुदातंगित आत्मनेपदम. सो यहाँ पर वर्ण हो, हलंत कोई भी व्यंजन हो, उसमें गकार की संज्ञा हुई है, कवर का पंचम वर्ण, अथवा जो स्वर की जो संज्ञा हुई है, इस संज्ञा वो स्वर अनुदात्त हो. अनुदातंगित आत्मनेपदी प्रत्ययः भवन्ति. यदि वो स्वर स्वरित है और व्यंजन में ञकार है, चवर का पंचम, स्वरित कर्तृभिप्राय क्रियाफले उभयपदिनः प्रत्ययः भवन्ति. शेषात् कर्तरि परस्मैपदम. तो हम लोग ने सबसे अनुदात्त को खत्म कर दिया, आत्मनेपदी. स्वरित को हम लोग ने उभयपदी में ले गए और बाकी क्या बचा? कौन सा बचा स्वर? उदात्त परस्मैपदम. तो हम बोल सकते हैं इसमें अनुदात्तेतः, जिसमें अनुदात्त की संज्ञा हुई है वो अनुदात्तेतः है. जिसमें स्वरित क्या स्वर की संज्ञा हुई वो स्वरितेतः है. और जो उदात्त है वो उदात्तेतः. उदात्त इत यस्य सः उदात्तेतः. तर्हि धातुः उदात्तेतः अस्ति तर्हि परस्मैपदी भवन्ति. और जिसमें यकार मकार छोड़ करके कोई भी अन्य स्वर की व्यंजन की संज्ञा हुई है तो वो परस्मैपदी है. समझ में आ रहा है? यकार ञकार. तो धातु क्या दो तरह के, अजंत और हलंत. अजंत जिसके अंत में स्वर है, जिसके अंत में व्यंजन है. और वो व्यंजन हम लोग तो एक सूत्र से करते हैं हलंत्यम, इसे हम लोग हटा देते हैं. अब उसमें दो केवल वर्ण देखने हैं. यदि गकार की संज्ञा हुई है वो आत्मनेपदी प्रत्यय हो और यकार की संज्ञा है वो उभयपदी होगा.
और बाकी शेष उभयपदी जो होगी। भी हलन जो भी व्यंजन है उसकी संज्ञा हुई है तो वो सभी उभयपदी सॉरी परस्मैपदी। सब परस्मैपदी होगी। We can also remember by the tongue, no? The tongue, ngakarah asti tatra. हाँ Nga. So, where ककारः there is nga, it's ञकारः विहाय atmanepadi. यकारः ञकारः विहाय ये व्यञ्जनानि स्युः तेषां यदा इत्संज्ञा भवति सः धातुः परस्मैपदी धातुः। अथा उदात्तेत्तः उदात्तस्वरस्य संज्ञा भवति सः धातु अपि परस्मैपदी भवति। Now see here shing swapne. Now identify the dhatu. Atmanepadi. Shet. Ing atmanepadi. She dhatu. Atmanepadi. Shing. Atmanepadi. Shete. Shete. See. She halantyam it anudatangita atmanepadam. Then she plus lat. लटस्थाने तिप्तझि लादेशः भवति वर्तमाने लट। देन कर्तरि शप् आगच्छति कर्तरि मम विवक्षा अस्ति यदो अदादिगण अस्ति अधिप्रभुतिभ्यः शपः इत्यनेन शप इत्यस्य लोपः भवति अथवा लुक् भवति not लोपः लुक् भवति। Luk is nothing but लोपः, but Panini has use 4 different words to mean the same thing. Lopaha, luk, shlu, and lupa. 4 meaning same, but all have different sangyas and different situations. Like it is hidden inside. Yeah, when he says uto vruddho luki hali, so adadi गण के जो भी हलंत धातु है उसकी उकार को वृद्धि होगी। और दूसरा जो हाँ सो ऐसे धातु ऐसे बोलते हैं तो ऐसे कुछ कार्य जैसे अब श्लू है उसमें भी ज्योत्यादि गण की धातु शपश्लू श्लू है तो क्यों उसने शप कहा श्लू कहा लोभ भी बोल सकते थे और उसने श्लू कहा क्योंकि उसको द्वित्व के लिए श्लौ इति उसको यूज करना था। जब वो श्लौ करेंगे तो सभी जुहोत्यादि गण की धातु आ जाएंगी श्लौ। द्वित्व प्रकरण जब हम करेंगे द्वित्वम जैसे दा धातु धा धातु ददाति दधाति जुहोति जुहोत्यादि गण धातु को सार्वधातु प्रक्रिया में द्वित्व होता है मतलब डबलिंग ऑफ धातु दा दा ददाति धा धा दधाति हु जुहोति। ठीक है द्वित्व होता है तो श्लौ कहने से श्लौ मतलब श्लू किसमें था जुहोत्यादि गण में तो श्लौ मतलब जो सप्तमी है यदि श्लौ परे अस्ति तर्हि सर्वेभ्यः धातुभ्यः द्वित्वं विधीयते। So she and actually here ta atam jha is the original pratyaya, but then there is a change in the pratyaya atmanepadim te ite ante. There is a sutra called tit atmanepadanam tere. So tasya ti संज्ञकः टी मालूम है सबको टी किसको बोलते हैं? सकारस्य इत् तित् लटी धातोः पूर्वे नहीं फिर बोल्ड हो गए सब आप। टी संज्ञा किसको बोलते हैं? टी संज्ञा किसकी होती है? अचोन्त्यादि टी। अंतिम अच के बारे में उसके बाद में जो भी वर्ण आते हैं उसको टी संज्ञा होती है। अच्छा यहाँ पर आप देखिए ता है इसको ता और अ है यहाँ पर ठीक है तो यह एक ही है यहाँ स्वर तो उसकी टी संज्ञा हुई तो क्या बोलता है जो टीत है टीत लकार होते हैं उसमें ए होता है अकार को तो यह अकार को एकार हो गया
तो त को ते हो गया। ते होता। Oh, से ठीक प्लस है, ते। टीत आत्मनेपदानाम टेरे, ये सूत्र है। लेकिन हम लोग को लकार प्रकरण प्रत्यय कैसे बनाने हैं वो अभी हम नहीं जाते हैं। हम लोग रेडीमेड जो प्रत्यय का लिस्ट है, हम लोग वो प्रत्यय यूज करके हम लोग तिङन्त प्रक्रिया में आगे बढ़ेंगे। लकार प्रत्यय कैसे बने उसमें हम लोग अभी नहीं जाएंगे। तो हर एक ओरिजिनल तो है तिप्त झी वाले 18 प्रत्यय, उसको अलग अलग आदेश होता है। आदेश करके हम लोग को रेडीमेड प्रत्यय मिले हैं, तो हम लोग रेडीमेड प्रत्यय को ही यूज करके आगे बढ़ेंगे। सो अभी तक हम लोग ने समझा सार्वधातुक अर्धातुक प्रक्रिया, लकार एंड विकर्ण प्रत्यय और उसको प्रयोग में कैसे लाना है। ठीक है, इदानीं प्रश्नाः सन्ति चेत् पृच्छन्तु। तो धार्वधातुक लकारः अस्माभिः दृष्टः, केन कारणेन सः सार्वधातुक लकारः इति नाम्ना ज्ञायते। यस्मिन् लकारे तिङन्त पदस्य निर्माण समय धातोः साक्षात् परः विना व्यवधानेन कश्चन सार्वधातुक प्रत्ययः तथा तिङ् प्रत्ययः दृश्यते, स सार्वधातुक लकारः इत्युच्यते। अत्र पश्यतु, अत्र जी जये इति भवादिगणस्य धातु अस्ति। जी इति धातु। Now mind that this is an atmane anudatta. अनुदात्ताङ्गित आत्मनेपदम्। So anudatta, when I'm saying atmanepadi, by default it is, there is no itsangya here. Okay, it is just that ikara is an atmanepadi. Ikara is anudatta. so it has to become ekaraha? No. No. No, no, no. So it will be a different thing. Vikarana pratyaya asti. So depending on the situation, we will affect the changes. Ji jayati. It will not become jayati because of the some difference. Adabhakshane, lat, atra ad and ti. There is no vikarana pratyaya atti. जुहोत्यादि डुदाई दाने, जुहोत्यादि गण से दा धातु अस्ति। ददाति और दत्ते, दत्ते ददत्वित्वं भवति। अस्तु, Dhatu's name is something else. Dudam, no, da dhatu. After the there are sangya two da only. dhatus, two da dhatu. उपदेशावस्थायाम् अस्ति दुदाय्। दुदाय् is an उपदेश अवस्थायां. So औपदेशिक धातुः दु इत्यस्य इत् संज्ञा भवति। केन सूत्रेण भवति? दु चुटु is for the pratyayah. Chutu is for pratyayah and for dhatu is aderi to davaha. Correct. Sorry, sir. Nyakarasya halantyam iti sutrena bhavati. So this is an yat dhatu. It will have two rupas. Ubhaypadi. Dadati as well as atmanepadi. Dadati and datte. Datte. So as far as here ardhatu lakarah asmabhi drishtaha, atra लुट् लकारस्य यदा प्रक्रियां कुर्मः तत्र स्थानेस्य इति लकार प्रत्ययो भवति. You were mentioning about that. Yeah. So here, as I was telling here, G Jayati, how does it happen? First G is converted to J by Sarvadhatuk Ardhadhatukayoho, then there is an Ayadi Sandhi. So Jaya iti Rupam Bhavati. Jayati.
प्रक्रिया अहं वदामि वा महोदय? किं वदति भगिनि? प्रक्रिया अहं वदामि वा इति। समयः अस्ति चेत् वदतु सर्वे। वदामि। 10 निमेषः अधिकतः। जी जयति इति धातु अस्ति, अत्र किमपि अनुबन्धवर्णाः नास्ति। अतः अस्माकं विवक्षा अस्ति लट्लकारस्य प्रथमपुरुष एकवचनरूपम्। अतः वर्तमानलट् इति योजयामः। अनन्तरं लट्लकारस्य प्रथम तिप् इति योजयामः। जी योग तिप् पकारस्य हलन्तम् इति सूत्रेण इत्संज्ञा भूत्वा तस्य लोपः इति सूत्रेण तस्य लोपः भवति। अनन्तरं जी योग ति एव तिष्ठति। जी धातु तु भुवादिगणस्य धातु अस्ति, अतः विकरणप्रत्ययः शप् इति योजयामः। क्षम्यतां। जी योग शप् योग ति। अत्र शप् मध्ये विद्यमान शकारस्य लषक् वदतिते इति सूत्रेण इत्संज्ञा भूत्वा तस्य लोपः इति सूत्रेण तस्य लोपः भवति। पकारस्य हलन्त्यम् इति सूत्रेण इत्संज्ञा भूत्वा पकारस्य लोपः अपि भवति, तस्य लोपः इति सूत्रेण। अनन्तरम् अ एव तिष्ठति। इदानीं जी योग अ योग ति। अत्र अ इति सार्वधातुकप्रत्ययः अस्ति इति वयं जानीमः। अतः इगन्तस्य गुणः भवति सार्वधातुक आर्धधातुकयोः इति सूत्रेण। इगन्तस्य अङ्गस्य अङ्गस्य आम् अङ्गस्य अपि भवति। अतः जिकारः जि इति अस्ति, अत्र जकारः इकारः अस्ति, अत्र इकारस्य एकारः भवति। जकारः एकारः अनन्तरम् अ अस्ति, अनन्तरं ति इति तिष्ठति। तत्र एकारः अकारयोः एचोवयावाः इति सूत्रेण ऐ भवति। इदानीम् अस्ति जकारः योग ऐ योग अ योग ति। जै योग आ योग ति। अत्र तिगन्तस्य तु अङ्गमस्ति अकारः, तद् तु इक् नास्ति, अतः अत्र गुणः न भवति। इदानीं वर्णमेलनमेव। जै योग अ योग ति जयति इति अन्तिमरूपं निष्पन्नम्। उत्तमं। साधु महोदय। वाणीश्री भगिनी, मनसि प्रश्नः अस्ति, अहं ज्ञातुं शक्नोमि। आम् महोदय, अत्र she told that the guna is not there, but G plus shap, when she told J. I am coming to that. What she told, I'm just writing here, okay? जी गुणः अस्ति इति एक निमिषं. So first G will be there and A plus T. So this is an shapah A. So this will make the ikara. Atra iganta anga asti. Iganta anga, mind that. So it will become J. J A plus T. यांता वांता देश संति यांता करके मैंने डायरेक्ट में लिख देता हूँ जय plus A plus T. So Jaya. Now you come here. Jaya and T. Now T also is a sarvadhatuka thing or ardhadhatuk pratyaya, and by the sutra sarvadhatuk ardhatukayoho atrasya api gunasya prasakti asti. परंतु गुण कुत्र भवति, कस्य स्थाने भवति? भवानी भगिनी मा वदतु इदानीं गुण कस्य स्थाने विधीयते? प्रथम अंगस्य स्थाने या, where is that ईको गुणवृद्धि, ईको गुणवृद्धि इक स्थाने. Okay. So there is Jaya, it is an Adanta Anga, there is no Ik Varna.
E, U, R, Ru. There is no ik varna. Uh-huh. So there is no guna. That's what she was Okay. telling. Bhagini was mentioning. That was he was mentioning, and Avanishri was lost totally. So I thought I must interfere. I must Yes. interfere. Okay. I hope Tadkaranaत् Vanishri एव Bhagini has joined the class, अन्तिमे- the Abhyasa class. Have you joined, Bhagini? No, she Vanishri will. Bhagini? Oh, yes, I am there. Jyotsna Bhagini. Yes. Astu. तर्हि अत्र तु वर्गः अस्ति वा किमपि सन्देशं न मया प्राप्तं No. ज्योत्सना Yeah, भगिनी you don't require any आरब्धवती वा abhyasa varga. No. आरब्धवती Agrima वा saptatah Arabdham. arapsyate. अस्तु अस्तु महोदय अधुना गृहकार्यं Dattavati. So you Dattavati. understand, Vanishri Bhagini, why the guna doesn't happen? Sure. Only I iganta have to angasya practice. guna vruddhi bhavati. Uh, Iko guna vruddhi. Okay. Yeah, I think I need more and more practice. I have to practice with more dhatus so that